कूजन्तं रामरामेति मधुरं मधुराक्षरम् आरुह्यकविता शाखाम् वन्दे वाल्मीकिकोकिलम् अञ्जनानन्दनं वीरम् जानकीशोकनाशनम् कपीशमक्षहन्तारम् वन्दे लङ्काभयं करम् भद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः यन्मङ्गलं सहस्राक्षे सर्वदेव नमस्कृते वृत्रनाशे समभवत्तत्ते भवतु मङ्गलम् सुपर्णस्य विनता कल्पयत्पुरा अमृतं प्रार्थयानस्य तत्ते भवतु मङ्गलम् अमृतोत्पादने दैत्या घृतो वज्रधरस्य यत् अदितिर्मङ्गलम् प्रादात्तत्ते भवतु मङ्गलम् त्रीन्विक्रमान् प्रक्रमतो विष्णो रमितते यदासीन् मङ्गलम् रामः तत्ते भवतु मङ्गलम् ऋतवस्सागराद्वीपा वेदालोकादिशश्च ते मङ्गलानि महाभाहो दिशन्तु तव गानने मङ्गलं भगवान् मङ्गलम् मधुसूदनं मङ्गलम् पुण्डरीकाक्षो मङ्गलम् गरुडध्वज मङ्गलम् भगवान् विष्णु मङ्गलम् मधुसूदन मङ्गलम् पुण्डरीकाक्षो मङ्गलम् गरुडध्वज गरुडध्वज मङ्गलम् गरुडध्वज कूजन्तम् राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता वन्दे वाल्मीकिकोकिलम् अञ्जनानन्दनम् नकी शोकनाशनम् कपीशमक्षहन्तारम् वन्दे लङ्काभयंकरम् रामाय रामभद्राय रामचन्द्राय वे रघुनाथाय नाथाय सीतायः पतये नमः यन्मङ्गळम् सहस्राक्षे सर्वदेव नमस्कृते वृत्रनाशे समभवत्तत्ते भवतु मङ्गलम् यन्मङ्गळं सुपर्णस्य विनता कल्पयत् पुरा अमृतम् प्रार्थयानस्य तत् ते भवतु मङ्गलम् अमृतोत्पादने दैत्या घृतो वज्रधरस्य यत् अदितिर्मङ्गलम् प्रादात्तत्ते भवतु मङ्गलम् विक्रमान् प्रक्रमतो विष्णो रमितते जसः यदासीन्मङ्गलं रामः तत्ते भवतु मङ्गलम् ऋतवः वेदालोक ते मङ्गलानि महाबाहो, दिशन्तु तवगानने मङ्गलं भगवान् विष्णुः मङ्गलं मधुसूदनः मङ्गलम् पुण्डरीकाक्षो मङ्गलम् गरुडध्वजः मङ्गलम् भगवान् विष्णु मङ्गलम् मधुसूदनः मङ्गलम् पुण्डरीकाक्षो मङ्गलं गरुडध्वज मङ्गलं गरुडध्वज मङ्गलं गरुडध्वज